ॐ अस्य श्री हनुमता शत्रुजयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमहावीरो हनुमान देवता मारुतात्मज इति सौं बीजम् अञ्जनी सूनुरतिप्रैं शक्तिः ॐ हा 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 इति कीलकम् श्रीरामभक्तीति हां प्राणः श्रीरामलक्ष्मणानन्द इति भां भीं भुं जीव ममारातिपराजनिमित्तशत्रुञ्जयस्तोत्रमन्त्रजपे विनियोगः। अथ कराङ्गन्यासः। ॐ ऐं श्रीं भां भीं भुं स्प्रें ख्रें स्रौं ह्रीं सौं हनुमते अङ्गुष्ठाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रें खें ह्रौं स्प्रें ग्रौं रामदूताय तर्जनीभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रें क्रें ह्रौं प्रें सौं लक्ष्मणप्राणदात्रे मध्यमाभ्यां नमः। ॐ ऐं श्रीं रां ह्रीं ह्रूं स्फ्रें स्रौं ह्रीं स्रौं अञ्जनीसूतये अनामिकाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें स्रौं स्रौं ह्रीं सीताशोकविनाशाय कनिष्ठिकाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें स्रौं ह्रीं स्रौं लङ्काप्रासादभञ्जनाय करतलकरपृष्ठाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें स्रौं ह्रीं स्रौं हनुमतये हृदयाय नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें स्रौं ह्रीं स्रौं रामदूताय शिरसे स्वाहा। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें स्रौं ह्रीं स्रौं लक्ष्मणप्राणदात्रे शिखाये वषट्। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें स्रौं ह्रीं स्रौं अञ्जनीसूताय नमः कवचाय हुं। ॐ ऐं श्रीं भां भीं भुं स्फ्रें ख्रैं स्रौं ह्रीं स्रौं सीताशोकविनाशाय नेत्रत्रजाय वषट्। ॐ ऐं श्रीं भां भीं भुं स्फ्रें ख्रैं स्रौं ह्रीं स्रौं लङ्काप्रासादभञ्जनाय अस्त्राय फट्। अथ ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवार्दिदर्पापहं देवेन्द्रप्रमुखाप्रशस्तयशसं दैदिप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवजनं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचिजं चारुवीरासनस्थं मौञ्जी यज्ञोपवीता भनररुचिशिखं शोभितं कुण्डलाङ्गं भक्तानाभीष्टदं प्रणतमुनिजनं वेदनादप्रमोदं ध्यायेद्देवं विधेयं प्लवगुणकुलपतिं गोष्पदीभूतवार्धिम्। वज्राङ्गं पिङ्गकेशाढ्यं सुवर्णकुण्डमण्डितं निगूढमुपसङ्गमं परावारपराक्रमं स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाभुजं हरिं भजे। सव्यहस्ते गदायुक्तं वामहस्ते कमण्डलुम् उद्यद्दक्षिणदौर्दण्डहनुमन्तं विचिन्तयेत। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें ह्रीं द्रौं नमो हनुमते। त्रैलोक्याक्रमणपराक्रमण श्रीरामभक्त मम परस्यत सर्वशत्रून् चतुर्वर्णसम्भवान्। पुं स्त्री नपुंसकान भूतभविष्यवर्तमान दुरस्तसमीपस्थान नानानामघेयान नानासङ्करजातीयान कलत्रपुत्रमित्रभृत्यबन्धु सौहृदसमेतान् प्रभुशक्तिसमेतान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्र सबकान् मन्त्री सचिवसखिन् आत्यन्ते कामक्षेणत्वरया एतद्दिनावधि नानोपार्यो मारय मारय शस्त्रेण छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय अक्षयकुमारवतपादाक्रमेण शीलातले त्रोटय त्रोटय घातय घातय बन्धय बन्धय भ्रामय भ्रामय भयातुराद्वी संज्ञा सद्यः कुरु कुरु भस्मीभूतानुरुद्धय भस्मीभूतानुरुद्धयः भक्तजनवत्सलसीता शोकापहारक सर्वत्र मानेनं च रक्ष रक्ष महारुद्रावतार हां हां हुं हुं भूतसङ्घे सह भक्षय भक्षय क्रुद्धचेतसा नखैर्विदारय नखैर्विदारय देशात् तस्मादुच्चाटय पिशाचवद भ्रंशय भ्रंशय घे घे हुं फट् स्वाहा। ॐ नमो भगवते हनुमते महाबलपराक्रमाय महाविपत्तिनिवारणाय भक्तजनमनकल्पना कल्पद्रुमाय दुष्टजनमनोरथस्तम्भकाय प्रभञ्जनप्राणप्रियाय स्वाहा। श्रीमन्तं हनुमन्तं मापरिपूद्भूभृत्तभ्रोराजितं वल्गनाद्वालिनिबद्धवैरिणीचयं चामिकरादिप्रभं रौषाद्रक्तपिशङ्गनेत्रनलिलं भ्रूभङ्गस्फुरत्प्रोद्य चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमौञ्जिनं युगदेहं विहेहात्मजा प्राणाधीशपारविन्द निरन्तं स्वान्तं कृतान्तं द्विषां ध्यायेवं समराङ्गस्थिता मथानीयसवृता पङ्कजे सम्पूजनोक्तविधिना सम्प्रार्थयेत् प्रार्थितम्। हनुमञ्जननी सुनो महाबलपराक्रमा लोलाङ्गलूलपातेन ममातरिनिपातया मर्कटाधीपमार्तण्डमण्डलग्रासकारका लोलाङ्गागूलपातेन ममातरिनिपातया अक्षक्षकपणिपिङ्गाक्षिताजिदाशृङ्घ्रया लोललाङ्गूले पातेन ममातरिनिपातया रुद्रावतार संसारदुःखभयापहारक लोललाङ्गुलपातेन ममातरिनिपातया श्रीरामचरणाम्भोज मधुपातीतमानसा लोललाङ्गूलपातेन ममातरिनिपातया बाली प्रमथक्रान्तसुग्रीवमोचनप्रभो लोललाङ्गूलपातेन ममातरिनिपातया सीताविरहवारिशमग्न सीतेशतारक लोलालाङ्गूलपातेन ममातरिनिपातया वक्षोराजतापग्नि दह्यमान जगद्वन। लोलालाङ्गूलपातेन ममातर्निपातया। ग्रस्ता शैलजगस्वास्त राक्षसाम्भोधिमन्दरा लोललाङ्गूलपातेन ममातरिणनिपातया। पुच्छगुच्छस्फुरद्वीर जगद्दग्धारिपत्तन लोललाङ्गूलपातेन ममातरिणनिपातया। जगन्मनोदुरुल्लङ्घ्य परावारविलङ्घया लोललाङ्गूलपातेन ममातरिणनिपातया। स्मृतमात्रसमस्तेष्ट पूरकप्रणितप्रिया लोललाङ्गूलपातेन ममातरिणनिपातया। रात्रिञ्चरचमूराशे कर्तनेकविकर्तना लोललाङ्गूलपातेन ममातरिणनिपातया। जानकी जानकी जानी प्रेमपात्रपरन्तपा लोललाङ्गूलपातेन ममातरिणनिपातया। भीमादिकमहावीर वीरवेषावतारक लोललाङ्गूलपातेन ममातरिणनिपातया। वैदेही विरहक्लान्त रामरोषेकविग्रहा लोललाङ्गूलपातेन ममातरिणनिपातया। वज्रान्नखदंष्ट्रेश वज्रावज्रागुण्ठना लोललाङ्गूलपातेन ममातरिणनिपातया। अखर्वगर्वगन्धर्व पर्वतो भेदनस्वरः लोललाङ्गूलपातेन ममातरिणनिपातया। लक्ष्मणप्राणसन्त्राण त्राणतीक्ष्णकराणवया लोललाङ्गूलपातेन ममातरिणनिपातया। रामादेवी प्रयोर्गार्त भरताद्यार्तिनाशना लोललाङ्गूलपातेन ममातरिणनिपातया। द्रोणाचलसमुक्षेप समुक्षिप्तारिवैभवा लोललाङ्गूलपातेन ममातरिणनिपातया। सीताशीर्वादसम्पन्न समस्तावयकाक्षता लोललाङ्गूलपातेन ममातरिणनिपातया। इत्येवमश्वतोत्पविष्ठ शत्रुञ्जय नाम पठं स्वयः सशीघ्रमेवास्तसमस्तशत्रु प्रमेदते मारुतत्प्रसादात्। इति श्रीशत्रुञ्जय हनुमत्स्तोत्रं सम्पूर्णम्। ॐ अस्य श्री हनुमतः शत्रुजयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमहावीरो हनुमान देवता। मारुतात्मज इति सौं बीजं अञ्जनी सूनरति प्रैं शक्तिः। ॐ हा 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 इति कीलकं। श्रीरामभक्तीति हां प्राणः। श्रीरामलक्ष्मणानन्द इति भां भीं भुं जीव। ममारातिपराजनिमित्तशत्रुञ्जयस्तोत्रमन्त्रजपे विनियोगः। अथ कराङ्गन्यासः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें ख्रें स्रौं ह्रीं सौं हनुमते अङ्गुष्ठाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें खें ह्रौं स्फ्रें ग्रौं रामदूताय तर्जनेभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें ह्रें ह्रौं ह्रीं सौं लक्ष्मणप्राणदात्रे मध्यमाभ्यां नमः। ॐ ऐं श्रीं रां ह्रीं ह्रूं स्फ्रें स्रौं ह्रीं स्रौं अञ्जनीसूतये अनामिकाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें ख्रें स्रौं स्रौं ह्रीं सीताशोकविनाशाय कनिष्ठिकाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रें ह्रौं ह्रैं स्रौं लङ्काप्रासादभञ्जनाय करतलकरपृष्ठाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रैं स्रौं ह्रैं स्रौं हनुमतये हृदयाय नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रैं स्रौं ह्रैं स्रौं रामदूताय शिरसे स्वाहा। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रैं स्रौं ह्रैं स्रौं लक्ष्मणप्राणदात्रे शिखाये वषट्। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रैं स्रौं ह्रैं स्रौं अञ्जनीसूताय नमः कवचाय हुं। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रैं स्रौं ह्रैं स्रौं सीताशोकविनाशाय नेत्रत्रजाय वषट्। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रैं क्रौं ह्रैं स्रौं लङ्काप्रासादभञ्जनाय अस्त्राय फट्। अथ ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवार्दिदर्पापहं देवेन्द्रप्रमुखाप्रशस्तयशसं दैदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवजनं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचिजं चारुवीरासनस्थं मौञ्जी यज्ञोपवीता भनररुचिशिखं शोभितं कुण्डलाङ्गं भक्तानाभीष्टदं प्रणतमुनिजनं वेदनादप्रमोदं ध्यायेद्देवं विधेयं प्लवगुणकुलपतिं गोष्पदीभूतवार्धिम्। वज्राङ्गं पिङ्गकेशाढ्यं सुवर्णकुण्डमण्डितं निगूढमुपसङ्गमं परावारपराक्रमं स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाभुजं हरिं भजे। सव्यहस्ते गदायुक्तं वामहस्ते कमण्डलुम् उद्यद्दक्षिणदौर्दण्डहनुमन्तं विचिन्तयेत। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रैं ह्रैं द्रौं नमो हनुमते। त्रैलोक्याक्रमणपराक्रमण श्रीरामभक्त मम परस्यत सर्वशत्रून् चतुर्वर्णसम्भवान् पुं स्त्रीनपुंसकान् भूतभविष्यवर्तमान दुरस्तसमीपस्थान नानानामघेयान नानासङ्करजातीयान् कलत्रपुत्रमित्रभृत्यबन्धु सौहृतसमेतान् प्रभुशक्तिसमेतान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्र सबकान् मन्त्री सचिव सखिन आत्यन्ते कामक्षेणत्वरया एतद्दिनावधि नानोपार्यो मारया मारय शस्त्रेण छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय अक्षयकुमारवतपादाक्रमेण शीलातले त्रोटय त्रोटय घातय घातय बन्धय बन्धय भ्रामय भ्रामय भयातुराद्वी संज्ञा सद्यः कुरु कुरु भस्मीभूतानुरुद्धय भस्मीभूतानुरुद्धयः भक्तजनवत्सलसीताशोकापहारक सर्वत्र मानेनं च रक्ष रक्ष महारुद्रावतार हां हां हुं हुं भूतसङ्घे सह भक्षय भक्षय क्रुद्धचेतसा नखैर्विदारय नखैर्विदारय देशात् तस्मादुच्चाटय पिशाचवद भ्रंशय भ्रंशय। घे घे हुं फट् स्वाहा। ॐ नमो भगवते हनुमते महाबलपराक्रमाय महाविपत्तिनिवारणाय भक्तजनमनकल्पना कल्पद्रुमाय दुष्टजनमनोरथस्तम्भकाय प्रभञ्जनप्राणप्रियाय स्वाहा। श्रीमन्तं हनुमन्तं मापरिपूद्भूभृत्तभ्रोराजितं वल्गनाद्वालिनिबद्धवैरिणीचयं चामिकरादिप्रभं रोषाद्रक्तपिशङ्गनेत्रनलिलं भ्रूभङ्गस्फुरत्प्रोद्य चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमौञ्जिनं युगदेहं विहेहात्मजा प्राणाधीशपारविन्द निरन्तं स्वान्तं कृतान्तं द्विषां ध्यायेवं समराङ्गस्थिता मथानीयसवृता पङ्कजे सम्पूजनोक्तविधिना सम्प्रार्थयेत् प्रार्थितम्। हनुमञ्जननी सुनो महाबलपराक्रमा लोलाङ्गलूलपातेन ममातरिनिपातया मर्कटाधीपमार्तण्डमण्डलग्रासकारका लोलाङ्गागूलपातेन ममातरिनिपातया अक्षक्षकपणिपिङ्गाक्षिताजिदाशृङ्घ्रया लोललाङ्गूले पातेन ममातरिनिपातया रुद्रावतार संसारदुःखभयापहारक लोललाङ्गुलपातेन ममातरिनिपातया श्रीरामचरणाम्भोज मधुपातीतमानसा लोललाङ्गूलपातेन ममातरिनिपातया बाली प्रमथक्रान्तसुग्रीवमोचन प्रभो लोललाङ्गूलपातेन ममातरिनिपातया सीताविरहवारिशमग्न सीतेशतारक लोलालाङ्गूलपातेन ममातरिनिपातया वक्षोराजतापग्नि दह्यमान जगद्वन लोलालाङ्गूलपातेन ममातरिनिपातया ग्रस्ताशैलजगस्वास्त राक्षसाम्भोधिमन्दरा लोललाङ्गूलपातेन ममातरिनिपातया पुच्छगुच्छस्फुरद्वीर जगद्दग्धारिपत्तन लोललाङ्गूलपातेन ममातरिनिपातया जगन्मनोदुरुल्लङ्घ्य परावारविलङ्घया लोललाङ्गूलपातेन ममातरिनिपातया स्मृतमात्रसमस्तेष्ट पूरकप्रणितप्रिया लोललाङ्गूलपातेन ममातरिनिपातया रात्रिञ्चरचमूराशे कर्तनेकविकर्तना लोललाङ्गूलपातेन ममातरिनिपातया जानकी जानकी जानी प्रेमपात्रपरन्तपा लोललाङ्गूलपातेन ममातरिनिपातया भीमादिकमहावीर वीरवेषावतारक लोललाङ्गूलपातेन ममातरिनिपातया वैदेही विरहक्लान्त रामरोषेकविग्रहा लोललाङ्गूलपातेन ममातरिनिपातया वज्रान्नखदंष्ट्रेश वज्रावज्रागुण्ठना लोललाङ्गूलपातेन ममातरिनिपातया। अखर्वगर्वगन्धर्व पर्वतो भेदनस्वरः। लोललाङ्गूलपातेन ममातरिणिनिपातया। लक्ष्मणप्राणसन्त्राण त्राणतीक्ष्णकराणवया। लोललाङ्गूलपातेन ममातरिणिनिपातया। रामादेवी प्रजोर्गार्त भरताद्यार्तिनाशना। लोललाङ्गूलपातेन ममातरिणिनिपातया। द्रोणाचलसमुक्षेप समुक्षिप्तारिवैभवा। लोललाङ्गूलपातेन ममातरिणिनिपातया। सीताशीर्वादसम्पन्न समस्तावयकाक्षता। लोललाङ्गूलपातेन ममातरिणिनिपातया। इत्येवमश्वतोत्पविष्ठ शत्रुञ्जयनामपठं स्वयः। सशीघ्रमेवास्तसमस्तशत्रु प्रमेदते मारुतत्प्रसादात्। इति श्रीशत्रुञ्जय हनुमत्स्तोत्रं सम्पूर्णम्। ॐ अस्य श्री हनुमता शत्रुजयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमहावीरो हनुमान देवता। मारुतात्मज इति सौं बीजम् अञ्जनी सूनुरति फ्रैं शक्तिः। ॐ हा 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 इति कीलकम्। श्रीरामभक्तीति ह्रां प्राणः। श्रीरामलक्ष्मणानन्द इति भां भीं भुं जीव। ममारातिपराजनिमित्तशत्रुञ्जयस्तोत्रमन्त्रजपे विनियोगः। अथ कराङ्गन्यासः। ॐ ऐं श्रीं वां भीं भुं स्प्रें ख्रें स्रौं ह्रीं सौं हनुमते अङ्गुष्ठाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रें खें ह्रौं स्प्रें ग्रौं रामदूताय तर्जनेभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रें क्रें ह्रौं ह्रीं सौं लक्ष्मणप्राणदात्रे मध्यमाभ्यां नमः। ॐ ऐं श्रीं रां ह्रीं ह्रूं स्प्रें स्रौं ह्रीं स्रौं अञ्जनीसूतये अनामिकाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ख्रैं स्रौं स्रौं ह्रैं सीताशोकविनाशाय कनिष्ठिकाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रें स्रौं ह्रैं स्रौं लङ्काप्रासादभञ्जनाय करतलकरपृष्ठाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ख्रैं स्रौं ह्रैं स्रौं हनुमतये हृदयाय नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ख्रैं स्रौं ह्रैं स्रौं रामदूताय शिरसे स्वाहा। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ह्रैं स्रौं ह्रैं स्रौं लक्ष्मणप्राणदात्रे शिखाये वषट्। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ह्रैं स्रौं ह्रैं स्रौं अञ्जनीसूताय नमः कवचाय हुं। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ह्रैं स्रौं ह्रैं स्रौं सीताशोकविनाशाय नेत्रत्रजाय वषट्। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ह्रैं स्रौं ह्रैं स्रौं लङ्काप्रासादभञ्जनाय अस्त्राय फट्। अथ ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवार्दिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं दैदीप्यमानं रुचा। सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवजनं पीताम्बरालङ्कृतम्। उद्यन्मार्तण्डकोटिप्रकटरुचिजं चारुवीरासनस्थं मौञ्जी यज्ञोपवीता। भनररुचिशिखं शोभितं कुण्डलाङ्गं भक्तानाभीष्टदं प्रणतमुनिजनं वेदनादप्रमोदं ध्यायेद्देवं विधेयं प्लवगुणकुलपतिं गोष्पदे भूतवार्धिं। वज्राङ्गं पिङ्गकेशाढ्यं सुवर्णकुण्डमण्डितं निगूढमुपसङ्गमं परावारपराक्रमं स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाभुजं हरिं भजे। सव्यहस्ते गदायुक्तं वामहस्ते कमण्डलुम् उद्यद्दक्षिणदौर्दण्ड हनुमन्तं विचिन्तयेत। ॐ ऐं श्रीं भां भीं भूं स्फ्रें क्रें ह्रें द्रौं नमो हनुमते। त्रैलोक्याक्रमणपराक्रमण श्रीरामभक्त मम परस्यत सर्वशत्रून् चतुर्वर्णसम्भवान् ॐ श्रीनपुंसकान् भूतभविष्यवर्तमान दुरस्तसमीपस्थान नानानामघेयान नानासङ्करजातीयान् कलत्रपुत्रमित्रभृत्यबन्धु सौहृतसमेतान् प्रभुशक्तिसमेतान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्र सबकान् मन्त्री सचिव सखिन आत्यन्ते कामक्षेणत्वरया एतद्दिनावधि नानोपार्यो मारया मारय शस्त्रेण छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय अक्षयकुमारवतपादाक्रमेण शीलातले त्रोटय त्रोटय घातय घातय बन्धय बन्धय भ्रामय भ्रामय भयातुराद्वी संज्ञा सद्यः कुरु कुरु भस्मीभूतानुरुद्धय भस्मीभूतानुरुद्धयः भक्तजनवत्सलसीता शोकापहारक सर्वत्र मानेनं च रक्ष रक्ष महारुद्रावतार हां हां हुं हुं भूतसङ्घे सह भक्षय भक्षय क्रुद्धचेतसा नखैर्विदारय नखैर्विदारय देशात् तस्मादुच्चाटय पिशाचवद भ्रंशय भ्रंशय घे घे हुं फट् स्वाहा। ॐ नमो भगवते हनुमते महाबलपराक्रमाय महाविपत्तिनिवारणाय भक्तजनमनकल्पना कल्पद्रुमाय दुष्टजनमनोरथस्तम्भकाय प्रभञ्जनप्राणप्रियाय स्वाहा। श्रीमन्तं हनुमन्तं मापरिपूद्भूभृत्तभ्रोराजितं वल्गनाद्वालिनिबद्धवैरिणीचयं चामिकरादिप्रभम् रौषाद्रक्तपिशङ्गनेत्रनलिलं भ्रूभङ्गस्फुरत्प्रोद्य चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमौञ्जिनं युगदेहं विहेहात्मजा प्राणाधीशपारविन्द निरन्तं स्वान्तं कृतान्तं द्विषां ध्यायेवं समराङ्गस्थिता मथानीयसवृता पङ्कजे सम्पूजनोक्तविधिना सम्प्रार्थयेत् प्रार्थितम्। हनुमञ्जननी सुनो महाबलपराक्रमा लोलाङ्गलूलपातेन ममातरिनिपातया मर्कटाधीपमार्तण्डमण्डलग्रासकारका। लोलाङ्गागुलपातेन ममातरिन् निपातया। अक्षक्षकपणिपिङ्गाक्षिकिताजिदाशृङ्घ्रया लोललाङ्गूले पातेन ममातरिन् निपातया। रुद्रावतार संसार दुःख भयापहारक लोललाङ्गुलपातेन ममातरिन् निपातया। श्रीरामचरणाम्भोज मधुपातीतमानसा लोललाङ्गूलपातेन ममातरिन् निपातया। बाली प्रमथक्रान्तसुग्रीवमोचन प्रभो लोललाङ्गूलपातेन ममातरिन् निपातया। सीताविरहवारिशमग्न सीतेशतारक लोलालाङ्गूलपातेन ममातरिन् निपातया। वक्षोराजतापग्नि दह्यमान जगद्वन लोलालाङ्गूलपातेन ममातरिन् निपातया। ग्रस्ताशैलजगस्वास्त राक्षसाम्भोधिमन्दरा लोललाङ्गूलपातेन ममातरिन् निपातया। पुच्छगुच्छस्फुरद्वीर जगद्दग्धारिपत्तन लोललाङ्गूलपातेन ममातरिन् निपातया। जगन्मनोदुरुल्लङ्घ्य परावारविलङ्घया लोललाङ्गूलपातेन ममातरिन् निपातया। स्मृतमात्रसमस्तेष्ट पूरकप्रणितप्रिया लोललाङ्गूलपातेन ममातरिन् निपातया। रात्रिञ्चरचमूराशे कर्तनेकविकर्तना लोललाङ्गूलपातेन ममातरिन् निपातया। जानकी जानकी जानी प्रेमपात्रपरन्तपा लोललाङ्गूलपातेन ममातरिन् निपातया। भीमादिकमहावीर वीरवेषावतारक लोललाङ्गूलपातेन ममातरिन् निपातया। वैदेही विरहक्लान्त रामरोषेकविग्रहा लोललाङ्गूलपातेन ममातरिन् निपातया। वज्रान्नखदंष्ट्रेश वज्रावज्रागुण्ठना लोललाङ्गूलपातेन ममातरिन् निपातया। अखर्वगर्वगन्धर्व पर्वतो भेदनस्वरः लोललाङ्गूलपातेन ममातरिन् निपातया। लक्ष्मणप्राणसन्त्राण त्राणतीक्ष्णकराणवया लोललाङ्गूलपातेन ममातरिन् निपातया। रामादेवी प्रयोर्गार्त भरताद्यार्तिनाशना लोललाङ्गूलपातेन ममातरिन् निपातया। द्रोणाचलसमुक्षेप समुक्षिप्तारिवैभवा लोललाङ्गूलपातेन ममातरिन् निपातया। सीताशीर्वादसम्पन्न समस्तावयकाक्षता लोललाङ्गूलपातेन ममातरिन् निपातया। इत्येवमश्वतोत्पविष्ठ शत्रुञ्जय नाम पठं स्वयः सशीघ्रमेवास्तसमस्तशत्रु प्रमेदते मारुतत्प्रसादात्। इति श्रीशत्रुञ्जय हनुमत्स्तोत्रं सम्पूर्णम्। ॐ अस्य श्री हनुमतः शत्रुजयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमहावीरो हनुमान देवता मारुतात्मज इति सौं बीजं अंजनी सूनरति प्रैं शक्तिः ॐ हा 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 इति कीलकं श्रीरामभक्तीति हां प्राणः। श्रीरामलक्ष्मणानन्द इति भां भीं भुं जीव ममारातिपराजनिमित्तशत्रुञ्जयस्तोत्रमन्त्रजपे विनियोगः। अथ कराङ्गन्यासः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें ख्रें स्रौं ह्रीं सौं हनुमते अङ्गुष्ठाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें खें ह्रौं स्फ्रें ग्रौं रामदूताय तर्जनेभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें ह्रौं ह्रीं सौं लक्ष्मणप्राणदात्रे मध्यमाभ्यां नमः। ॐ ऐं श्रीं रां ह्रीं ह्रूं स्फ्रें स्रौं ह्रीं स्रौं अञ्जनीसूतये अनामिकाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें ख्रें स्रौं स्रौं ह्रीं सीताशोकविनाशाय कनिष्ठिकाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें ह्रौं ह्रीं स्रौं लङ्काप्रासादभञ्जनाय करतलकरपृष्ठाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें स्रौं ह्रीं स्रौं हनुमतये हृदयाय नमः। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें स्रौं ह्रीं स्रौं रामदूताय शिरसे स्वाहा। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें स्रौं ह्रीं स्रौं लक्ष्मणप्राणदात्रे शिखाये वषट्। ॐ ऐं श्रीं भां भीं भुं स्फ्रें क्रें स्रौं ह्रीं स्रौं अञ्जनीसूताय नमः कवचाय हुम्। ॐ ऐं श्रीं भां भीं भुं स्फ्रें ख्रें स्रौं ह्रीं स्रौं सीताशोकविनाशाय नेत्रत्रजाय वषट्। ॐ ऐं श्रीं भां भीं भुं स्फ्रें ख्रें स्रौं ह्रीं स्रौं लङ्काप्रासादभञ्जनाय अस्त्राय फट्। अथ ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवार्दिदर्पापहं देवेन्द्रप्रमुखाप्रशस्तयशसं दैदिप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवजनं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचिजं चारुवीरासनस्थं मौञ्जी यज्ञोपवीता भनररुचिशिखं शोभितं कुण्डलाङ्गं भक्तानाभीष्टदं प्रणतमुनिजनं वेदनादप्रमोदं ध्यायेद्देवं विधेयं प्लवगुणकुलपतिं गोष्पदीभूतवार्धिम्। वज्राङ्गं पिङ्गकेशाढ्यं सुवर्णकुण्डमण्डितं निगूढमुपसङ्गमं परावारपराक्रमं स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाभुजं हरिं भजे। सव्यहस्ते गदायुक्तं वामहस्ते कमण्डलुम् उद्यद्दक्षिणदौर्दण्डहनुमन्तं विचिन्तयेत। ॐ ऐं श्रीं भां भीं भुं स्फ्रें ख्रें ह्रीं द्रौं नमो हनुमते। त्रैलोक्याक्रमणपराक्रमण श्रीरामभक्त मम परस्यत सर्वशत्रून् चतुर्वर्णसम्भवान् पुं स्त्रीनपुंसकान् भूतभविष्यवर्तमान दुरस्तसमीपस्थान नानानामघेयान नानासङ्करजातीयान् कलत्रपुत्रमित्रभृत्यबन्धु सौहृतसमेतान् प्रभुशक्तिसमेतान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्र सबकान् मन्त्री सचिव सखिन आत्यन्ते कामक्षेण त्वरया एतद्दिनावधि नानोपार्यो मारय मारय शस्त्रेण छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय अक्षयकुमारवतपादाक्रमेण शीलातले त्रोटय त्रोटय घातय घातय बन्धय बन्धय भ्रामय भ्रामय भयातुराद्वी संज्ञा सद्यः कुरु कुरु भस्मीभूतानुरुद्धय भस्मीभूतानुरुद्धयः भक्तजनवत्सलसीता शोकापहारक सर्वत्र मानेनं च रक्ष रक्ष महारुद्रावतार हां हां हुं हुं भूतसङ्घे सह भक्षय भक्षय क्रुद्धचेतसा नखैर्विदारय नखैर्विदारय देशात् तस्मादुच्चाटय पिशाचवद भ्रंशय भ्रंशय घे घे हुं फट् स्वाहा। ॐ नमो भगवते हनुमते महाबलपराक्रमाय महाविपत्तिनिवारणाय भक्तजनमनकल्पना कल्पद्रुमाय दुष्टजनमनोरथस्तम्भकाय प्रभञ्जनप्राणप्रियाय स्वाहा। श्रीमन्तं हनुमन्तं मापरिपूद्भूभृत्तभ्रोराजितं वल्गनाद्वालिनिबद्धवैरिणीचयं चामिकरादिप्रभम् रोषाद्रक्तपिशङ्गनेत्रनलिलं भ्रूभङ्गस्फुरत्प्रोद्य चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमौञ्जिनं युगदेहं विहेहात्मजा प्राणाधीशपारविन्द निरन्तं स्वान्तं कृतान्तं द्विषां ध्यायेवं समराङ्गस्थिता मथानीयसवृता पङ्कजे सम्पूजनोक्तविधिना सम्प्रार्थयेत् प्रार्थितम्। हनुमञ्जननी सुनो महाबलपराक्रमा लोलाङ्गलूलपातेन ममातरिनिपातया मर्कटाधीपमार्तण्डमण्डलग्रासकारका लोलाङ्गागूलपातेन ममातरिनिपातया अक्षक्षकपणिपिङ्गाक्षिताजिदाशृङ्घ्रया लोललाङ्गूले पातेन ममातरिनिपातया रुद्रावतार संसारदुःखभयापहारक लोललाङ्गुलपातेन ममातरिनिपातया श्रीरामचरणाम्भोज मधुपातीतमानसा लोललाङ्गूलपातेन ममातरिनिपातया बाली प्रमथक्रान्तसुग्रीवमोचन प्रभो लोललाङ्गूलपातेन ममातरिनिपातया सीताविरहवारिशमग्न सीतेशतारक लोलालाङ्गूलपातेन ममातरिनिपातया वक्षोराजतापग्नि दह्यमान जगद्वन लोलालाङ्गूलपातेन ममातरिनिपातया ग्रस्ताशैलजगस्वास्त राक्षसाम्भोधिमन्दरा लोललाङ्गूलपातेन ममातरिनिपातया पुच्छगुच्छस्फुरद्वीर जगद्दग्धारिपत्तन लोललाङ्गूलपातेन ममातरिनिपातया। जगन्मनो दुरुल्लङ्घ्य परावारविलङ्घया लोललाङ्गूलपातेन ममातरिर्निपातया स्मृतमात्रसमस्तेष्ट पूरकप्रणितप्रिया लोललाङ्गूलपातेन ममातरिर्निपातया रात्रिञ्चरचमूराशे कर्तनेकविकर्तना लोललाङ्गूलपातेन ममातरिर्निपातया जानकी जानकी जानी प्रेमपात्रपरन्तपा लोललाङ्गूलपातेन ममातरिर्निपातया भीमादिकमहावीर वीरवेषावतारक लोललाङ्गूलपातेन ममातरिर्निपातया वैदेही विरहक्लान्त रामरोषेकविग्रहा लोललाङ्गूलपातेन ममातरिर्निपातया वज्रान्नखदंष्ट्रेश वज्रावज्रागुण्ठना लोललाङ्गूलपातेन ममातरिर्निपातया अखर्वगर्वगन्धर्व पर्वतो भेदनस्वरः लोललाङ्गूलपातेन ममातरिर्निपातया लक्ष्मणप्राणसन्त्राण त्राणतीक्ष्णकराणवया लोललाङ्गूलपातेन ममातरिर्निपातया रामादेवी प्रजोर्गार्त भरताद्यार्तिनाशना लोललाङ्गूलपातेन ममातरिर्निपातया द्रोणाचलसमुक्षेप समुक्षिप्तारिवैभवा लोललाङ्गूलपातेन ममातरिर्निपातया सीताशीर्वादसम्पन्न समस्तावयकाक्षता लोललाङ्गूलपातेन ममातरिर्निपातया इत्येवमश्वतोत्पविष्ठ शत्रुञ्जयनामपठं स्वयः सशीघ्रमेवास्तसमस्तशत्रु प्रमेदते मारुतत्प्रसादात्। इति श्रीशत्रुञ्जय हनुमत्स्तोत्रं सम्पूर्णम्। ॐ अस्य श्री हनुमतः शत्रुजयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमहावीरो हनुमान देवता मारुतात्मज इति सौं बीजम् अञ्जनी सूनरति प्रैं शक्तिः ॐ हा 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 इति कीलकम् श्रीरामभक्तीति ह्रां प्राणः श्रीरामलक्ष्मणानन्द इति भां भीं भुं जीव ममारातिपराजनिमित्तशत्रुञ्जयस्तोत्रमन्त्रजपे विनियोगः। अथ कराङ्गन्यासः। ॐ ऐं श्रीं भां भीं भुं स्प्रें ख्रें स्रौं ह्रीं सौं हनुमते अङ्गुष्ठाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रें खें ह्रौं स्प्रें ग्रौं रामदूताय तर्जनेभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रें क्रें ह्रौं प्रें सौं लक्ष्मणप्राणदात्रे मध्यमाभ्यां नमः। ॐ ऐं श्रीं रां ह्रीं ह्रूं स्प्रैं स्रौं ह्रीं स्रौं अञ्जनीसूतये अनामिकाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रैं स्रौं स्रौं ह्रैं सीताशोकविनाशाय कनिष्ठिकाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रें स्रौं ह्रैं स्रौं लङ्काप्रासादभञ्जनाय करतलकरपृष्ठाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रैं स्रौं ह्रैं स्रौं हनुमतये हृदयाय नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रैं स्रौं ह्रैं स्रौं रामदूताय शिरसे स्वाहा। ॐ ऐं श्रीं भां भीं भुं स्प्रैं प्रैं स्रौं ह्रैं स्रौं लक्ष्मणप्राणदात्रे शिखायै वषट्। ॐ ऐं श्रीं भां भीं भुं स्प्रैं प्रैं स्रौं ह्रैं स्रौं अञ्जनीसूताय नमः कवचाय हुं। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ह्रैं स्रौं ह्रैं स्रौं सीताशोकविनाशाय नेत्रत्रजाय वषट्। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ह्रैं स्रौं ह्रैं स्रौं लङ्काप्रासादभञ्जनाय अस्त्राय फट्। अथ ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवार्दिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं दैदिप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवजनं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचिजं चारुवीरासनस्थं मौञ्जी यज्ञोपवीता भनररुचिशिखं शोभितं कुण्डलाङ्गं भक्तानाभीष्टदं प्रणतमुनिजनं वेदनादप्रमोदं ध्यायेद्देवं विधेयं प्लवगुणकुलपतिं गोष्पदीभूतवार्धिं। वज्राङ्गं पिङ्गकेशाढ्यं सुवर्णकुण्डमण्डितं निगूढमुपसङ्गमं परावारपराक्रमं स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाभुजं हरिं भजे। सव्यहस्ते गदायुक्तं वामहस्ते कमण्डलुम् उद्यद्दक्षिणदौर्दण्डहनुमन्तं विचिन्तयेत। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ह्रैं ह्रैं द्रौं नमो हनुमते। त्रैलोक्याक्रमणपराक्रमण श्रीरामभक्त मम परस्यत सर्वशत्रून् चतुर्वर्णसम्भवान् पुं स्त्रीनपुंसकान् भूतभविष्यवर्तमान दुरस्तसमीपस्थान नानानामघेयान नानासङ्करजातीयान् कलत्रपुत्रमित्रभृत्यबन्धु सौहृतसमेतान् प्रभुशक्तिसमेतान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्र सबकान् मन्त्री सचिवसखिन् आत्यन्ते कामक्षेण त्वरया एतद्दिनावधि नानोपार्यो मारया मारय शस्त्रेण छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय अक्षयकुमारवतपादाक्रमेण शीलातले त्रोटय त्रोटय घातय घातय बन्धय बन्धय भ्रामय भ्रामय भयातुराद्वी संज्ञा सद्यः कुरु कुरु भस्मीभूतानुरुद्धय भस्मीभूतानुरुद्धयः भक्तजनवत्सलसीता शोकापहारक सर्वत्र मानेनं च रक्ष रक्ष महारुद्रावतार हां हां हुं हुं भूतसङ्घे सह भक्षय भक्षय क्रुद्धचेतसा नखैर्विदारय नखैर्विदारय देशात् तस्मादुच्चाटय पिशाचवद भ्रंशय भ्रंशय घे घे हुं फट् स्वाहा। ॐ नमो भगवते हनुमते महाबलपराक्रमाय महाविपत्तिनिवारणाय भक्तजनमनकल्पना कल्पद्रुमाय दुष्टजनमनोरथस्तम्भकाय प्रभञ्जनप्राणप्रियाय स्वाहा। श्रीमन्तं हनुमन्तं मापरिपूद्भूभृत्तभ्रोराजितं वल्गनाद्वालिनिबद्ध वैरिणी चयं चामिकरादिप्रभं रौषाद्रक्तपिशङ्गनेत्रनलिलं भ्रूभङ्गस्फुरत्प्रोद्य चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमौञ्जिनं युगदेहं विहेहात्मजा प्राणाधीशपदारविन्द निरन्तं स्वान्तं कृतान्तं द्विषां ध्यायेवं समराङ्गस्थिता मथानीयसवृता पङ्कजे सम्पूजनोक्तविधिना सम्प्रार्थयेत् प्रार्थितम्। हनुमञ्जननी सुनो महाबलपराक्रमा लोलाङ्गलूलपातेन ममातरिनिपातया मर्कटाधीपमार्तण्डमण्डलग्रासकारका लोलाङ्गागूलपातेन ममातरिनिपातया अक्षक्षकपणिपिङ्गाक्षिताजिदाशृङ्घ्रया लोललाङ्गूले पातेन ममातरिनिपातया रुद्रावतार संसारदुःखभयापहारक लोललाङ्गुलपातेन ममातरिनिपातया श्रीरामचरणाम्भोज मधुपातीतमानसा लोललाङ्गूलपातेन ममातरिनिपातया बाली प्रमथक्रान्तसुग्रीवमोचन प्रभो लोललाङ्गूलपातेन ममातरिनिपातया सीताविरहवारिशमग्न सीतेशतारक लोलालाङ्गूलपातेन ममातरिनिपातया वक्षोराजतापग्नि दह्यमान जगद्वन लोलालाङ्गूलपातेन ममातरिनिपातया ग्रस्ता शैलजगस्वास्त राक्षसाम्भोधिमन्दरा लोललाङ्गूलपातेन ममातरिनिपातया पुच्छगुच्छस्फुरद्वीर जगद्दग्धारिपत्तन लोललाङ्गूलपातेन ममातरिनिपातया जगन्मनोदुरुल्लङ्घ्य परावारविलङ्घया लोललाङ्गूलपातेन ममातरिनिपातया स्मृतमात्रसमस्तेष्ट पूरकप्रणितप्रिया लोललाङ्गूलपातेन ममातरिनिपातया रात्रिञ्चरचमूराशे कर्तनेकविकर्तना लोललाङ्गूलपातेन ममातरिनिपातया जानकी जानकी जानी प्रेमपात्रपरन्तपा लोललाङ्गूलपातेन ममातरिनिपातया भीमादिकमहावीर वीरवेषावतारक लोललाङ्गूलपातेन ममातरिनिपातया वैदेही विरहक्लान्त रामरोषेकविग्रहा लोललाङ्गूलपातेन ममातरिनिपातया वज्रान्नखदंष्ट्रेश वज्रावज्रागुण्ठना लोललाङ्गूलपातेन ममातरिनिपातया अखर्वगर्वगन्धर्व पर्वतो भेदनस्वरः लोललाङ्गूलपातेन ममातरिनिपातया लक्ष्मणप्राणसन्त्राण त्राणतीक्ष्णकराणवया लोललाङ्गूलपातेन ममातरिनिपातया रामादेवी प्रजोर्गार्त भरताद्यार्तिनाशना लोललाङ्गूलपातेन ममातरिनिपातया। द्रोणाचलसमुक्षेप समुक्षिप्तारिवैभवा लोललाङ्गूलपातेन ममातर्णनिपातया सीताशीर्वादसम्पन्न समस्तावयकाक्षता लोललाङ्गूलपातेन ममातर्णनिपातया। इत्येवमश्वतोत्पविष्ठ शत्रुञ्जय नाम पठं स्वयः सशीघ्रमेवास्तसमस्तशत्रु प्रमेदते मारुतत्प्रसादात्। इति श्रीशत्रुञ्जय हनुमत्स्तोत्रं सम्पूर्णम्। ॐ अस्य श्री हनुमतः शत्रुजयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमहावीरो हनुमान देवता मारुतात्मज इति सौं बीजम् अञ्जनी सूनुरति प्रैं शक्तिः ॐ हा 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 इति कीलकम् श्रीरामभक्तीति ह्रां प्राणः श्रीरामलक्ष्मणानन्द इति भां भीं भुं जीव ममारातिपराजनिमित्तशत्रुञ्जयस्तोत्रमन्त्रजपे विनियोगः। अथ कराङ्गन्यासः। ॐ ऐं श्रीं भां भीं भुं स्प्रें ख्रें स्रौं ह्रीं सौं हनुमते अङ्गुष्ठाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रें खें ह्रौं स्प्रें ग्रौं रामदूताय तर्जनेभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रें क्रें ह्रौं प्रें सौं लक्ष्मणप्राणदात्रे मध्यमाभ्यां नमः। ॐ ऐं श्रीं रां ह्रीं ह्रूं स्प्रें स्रौं ह्रीं स्रौं अञ्जनीसूतये अनामिकाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ख्रैं स्रौं स्रौं ह्रैं सीताशोकविनाशाय कनिष्ठिकाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं क्रें स्रौं ह्रैं स्रौं लङ्काप्रासादभञ्जनाय करतलकरपृष्ठाभ्यां नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ख्रैं स्रौं ह्रैं स्रौं हनुमतये हृदयाय नमः। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ख्रैं स्रौं ह्रैं स्रौं रामदूताय शिरसे स्वाहा। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ह्रैं स्रौं ह्रैं स्रौं लक्ष्मणप्राणदात्रे शिखाये वषट्। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ह्रैं स्रौं ह्रैं स्रौं अञ्जनीसूताय नमः कवचाय हुं। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ह्रैं स्रौं ह्रैं स्रौं सीताशोकविनाशाय नेत्रत्रजाय वषट्। ॐ ऐं श्रीं भां भीं भुं स्प्रैं ख्रैं स्रौं ह्रैं स्रौं लङ्काप्रासादभञ्जनाय अस्त्राय फट। अथ ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवार्दिदर्पापहं देवेन्द्रप्रमुखाप्रशस्तयशसं दैदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवजनं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचिजं चारुवीरासनस्थं मौञ्जी यज्ञोपवीता भनररुचिशिखं शोभितं कुण्डलाङ्गं भक्तानाभीष्टदं प्रणतमुनिजनं वेदनादप्रमोदं ध्यायेद्देवं विधेयं प्लवगुणकुलपतिं गोष्पदीभूतवार्धिं वज्राङ्गं पिङ्गकेशाढ्यं सुवर्णकुण्डमण्डितं निगूढमुपसङ्गमं परावारपराक्रमं। स्फटिकाभं सुवर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलध्वजसंशोभिमुखाभुजं हरिं भजे। सव्यहस्ते गदायुक्तं वामहस्ते कमण्डलुम् उद्यद्दक्षिणदौर्दण्डहनुमन्तं विचिन्तयेत। ॐ ऐं श्रीं भां भीं भूं स्फ्रें ह्रें ह्रीं द्रौं नमो हनुमते। त्रैलोक्याक्रमणपराक्रमण श्रीरामभक्त मम परस्यत सर्वशत्रून् चतुर्वर्णसम्भवान् पुं स्त्रीनपुंसकान् भूतभविष्यवर्तमान दुरस्तसमीपस्थान् नानानामघेयान् नानासङ्करजातीयान् कलत्रपुत्रमित्रभृत्यबन्धु सौहृतसमेतान् प्रभुशक्तिसमेतान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्रसबकान् मन्त्री सचिवसखिन् आत्यन्ते कामक्षेणत्वरया एतद्दिनावधि नानोपार्यो मारया मारय शस्त्रेण छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय अक्षयकुमारवतपादाक्रमेण शीलातले त्रोटय त्रोटय घातय घातय बन्धय बन्धय भ्रामय भ्रामय भयातुराद्वी संज्ञा सद्यः कुरु कुरु भस्मीभूतानुरुद्धय भस्मीभूतानुरुद्धयः। भक्तजनवत्सलसीता शोकापहारक सर्वत्र मानेनं च रक्ष रक्ष महारुद्रावतार। हां हां हुं हुं भूतसङ्घे सह भक्षय भक्षय क्रुद्धचेतसा नखैर्विदारय नखैर्विदारय देशात् तस्मादुच्चाटय पिशाचवद भ्रंशय भ्रंशय घे घे हुं फट् स्वाहा। ॐ नमो भगवते हनुमते महाबलपराक्रमाय महाविपत्तिनिवारणाय भक्तजनमनकल्पना कल्पद्रुमाय दुष्टजनमनोरथस्तम्भकाय प्रभञ्जनप्राणप्रियाय स्वाहा। श्रीमन्तं हनुमन्तं मापरिपूद्भूभृत्तभ्रोराजितं वल्गनाद्वालिनिबद्धवैरिणी च यं चामिकरादिप्रभम् रोषाद्रक्तपिशङ्गनेत्रनलिलं भ्रूभङ्गस्फुरत्प्रोद्य चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमौञ्जिनं युगदेहं विहेहात्मजा प्राणाधीशपारविन्द निरन्तं स्वान्तं कृतान्तं द्विषां ध्यायेवं समराङ्गस्थिता मथानीयसवृता पङ्कजे सम्पूजनोक्तविधिना सम्प्रार्थयेत् प्रार्थितम्। हनुमञ्जननी सुनो महाबलपराक्रमा लोलाङ्गलूलपातेन ममातरिनिपातया मर्कटाधीपमार्तण्डमण्डलग्रासकारका लोलाङ्गागूलपातेन ममातरिनिपातया अक्षक्षकपणिपिङ्गाक्षिताजिदाशृङ्घ्रया लोललाङ्गूले पातेन ममातरिनिपातया रुद्रावतार संसारदुःखभयापहारक लोललाङ्गुलपातेन ममातरिनिपातया श्रीरामचरणाम्भोज। मधुपातीतमानसा लोललाङ्गूलपातेन ममातऋणनिपातया। बाली प्रमथक्रान्तसुग्रीवमोचनप्रभो लोललालाङ्गूलपातेन ममातऋणनिपातया। सीताविरहवारिशमग्न सीतेशतारक लोलालाङ्गूलपातेन ममातऋणनिपातया। वक्षोराजतापग्नि दह्यमान जगद्वन लोलालाङ्गूलपातेन ममातऋणनिपातया। ग्रस्ताशैलजगस्वास्त राक्षसाम्भोधिमन्दरा लोललाङ्गूलपातेन ममातऋणनिपातया। पुच्छगुच्छस्फुरद्वीर जगद्दग्धारिपत्तन लोललाङ्गूलपातेन ममातऋणनिपातया। जगन्मनोदुरुल्लङ्घ्य परावारविलङ्घया लोललाङ्गूलपातेन ममातऋणनिपातया। स्मृतमात्रसमस्तेष्ट पूरकप्रणितप्रिया लोललाङ्गूलपातेन ममातऋणनिपातया। रात्रिञ्चरचमूराशीकर्तनेकविकर्तना लोललाङ्गूलपातेन ममातऋणनिपातया। जानकी जानकी जानी प्रेमपात्रपरन्तपा लोललाङ्गूलपातेन ममातऋणनिपातया। भीमादिकमहावीर वीरवेषावतारक लोललाङ्गूलपातेन ममातऋणनिपातया। वैदेही विरहक्लान्त रामरोषेकविग्रहा लोललाङ्गूलपातेन ममातऋणनिपातया। वज्रान्नखदंष्ट्रेश वज्रावज्रागुण्ठना लोललाङ्गूलपातेन ममातऋणनिपातया। अखर्वगर्वगन्धर्व पर्वतो भेदनस्वरः लोललाङ्गूलपातेन ममातऋणनिपातया। लक्ष्मणप्राणसन्त्राण त्राणतीक्ष्णकराणवया लोललाङ्गूलपातेन ममातऋणनिपातया। रामादेवी प्रजोर्गार्त भरताद्यार्तिनाशना लोललाङ्गूलपातेन ममातऋणनिपातया। द्रोणाचलसमुक्षेप समुक्षिप्तारिवैभवा लोललाङ्गूलपातेन ममातऋणनिपातया। सीताशीर्वादसम्पन्न समस्तावयकाक्षता लोललाङ्गूलपातेन ममातऋणनिपातया। इत्येवमश्वतोत्पविष्ठ शत्रुञ्जय नाम पठं स्वयः सशीघ्रमेवास्तसमस्तशत्रु प्रमेदते मारुतत्प्रसादात्। इति श्रीशत्रुञ्जय हनुमत्स्तोत्रं सम्पूर्णम्।